नमः शंभवाय च मयोभवाय च नमः शंकराय च मयस्कराय च नमः शिवाय च शिवतराय च सर्व कल्याणकारिणे शंभवाय प्रणम्य सर्वोत्तम सुख प्रदात्रे मयोभवाय प्रणम्य समेषां मंगलकर्त्रिणे शंकराय च प्रणम्य अत्र उपस्थितः अयमहं नीतीश भारद्वाजः सानन्दं स्वागत पुरस्सरं भवतां समेषामपि समभिवन्दनं समाचरामि। मयस्कराय शिवाय शिवतराय च सहृदयं सन्नमनं संस्मर्य भवतां समीक्षकाणां इयमहं लता अपि प्रणतिपरम् अभिवन्दनं करोमि। दर्शकाः, संस्कृत ज्ञान विज्ञान सम्बलितस्य वार्तावलीति कार्यक्रमस्य पुनरपि नूतनमेकम् अङ्कमादाय उपस्थिताः वयम् आगामिनम् अर्धहोरापर्यन्तं ससंस्कृतं समाचरिष्यामः भवतां ज्ञानान्वितं मनोरञ्जनम्। अवश्यं नीतीश, परं विभिन्न प्रभागयुतः मनोरञ्जकः एषः कार्यक्रमः समारब्धः स्यात् ततः पूर्वं साहित्यशास्त्रेषु समुल्लिखितं नीतिपरं सुभाषितं प्रस्तुमः। सदयं हृदयं यस्य भाषितं सत्यभूषितं कायः परहिते यस्य कलिस्तस्य करोति किं कलिस्तस्य करोति किम्। जिसका हृदय करुणा से भरा है, वाणी सत्य से सुशोभित है और जो दूसरों के कल्याण के लिए कार्य करता है, उसे कोई भी नुकसान नहीं पहुंचा सकता, काल भी नहीं। Whose heart is filled with compassion, speech is adorned with truth, and who works for the benefaction of others, nobody can harm him, nor even Kaal. सत्यमेव सदयं सहृदयं संधारयतां जनानां वाणी तु सत्यभूषिता भवति एव। तैः कृताः गतिविधयः अपि भवन्ति सत्याचारभूषिताः परेषां हितकारकाश्च। समुचितं ब्रूते। अत्र अस्माकम् अग्रिमः प्रवाही वार्ता प्रभागः आसप्ताहम् आचर्यमाणम् आचरणमेव प्रकाशयति। आयान्तु अवलोकयामः गतसप्ताहावधौ समाचरिताः संकलिताश्च साप्ताहिकीः प्रवाही वार्ताः। प्रधानमंत्री नरेंद्र मोदी नवदिल्ली स्थिते राष्ट्रीय कृषि विज्ञान केन्द्रे आयोज्यमानस्य 32तमान्ता राष्ट्रीय कृष्यर्थशास्त्रिणां सम्मेलनस्य औपचारिकम् उद्घाटनं कृत्वा जनसमूहं सम्बोधितवान्। सः उक्तवान् यत् अस्माकं ग्रन्थेषु कृषिं प्रति वैज्ञानिकदृष्टिकोणानुकरणं भवति। वर्तमानसमये अपि ऋतुं ध्यात्वा कृषियोजना निर्मीयते। ध्येयं यत् त्रिवार्षिके एतस्मिन् सम्मेलने 75 देशानां प्रायः 1000 सम्बद्धाः प्रतिनिधयः सम्मिलिताः सन्ति। प्रधानमंत्री नरेंद्र मोदी भारतं समागतस्य वियतनाम देशस्य प्रधानमन्त्रिणा फाम मिन्ह चिन्ह इत्येतं सम्मिल्य द्विपक्षीयां वार्तां कृतवान्। फाम मिन्ह चिन्ह इत्येषः राष्ट्रपतिम् उपराष्ट्रपतिम् अपि मिलितवान्। इतः पूर्वं राष्ट्रपतिभवने तदीयम् औपचारिकं स्वागतमपि समनुष्ठितम्। भारत वियतनाम सम्बन्धान् इतोपि दृढयितुं तदीयः एषः प्रवासः महत्त्वपूर्णः ख्याप्यते। वियतनाम देशस्य भारतस्य च मध्ये समाचरितेषु महत्त्वपूर्णेषु सन्धिपत्रेषु आकाशवाणी दूरदर्शन प्रसारणपरकः पारस्परिकः सहयोगः अपि सम्मिलितः अस्ति। एतदर्थं लोकप्रसारकं प्रसारभारती इत्येतम् अथ दि वॉइस ऑफ वियतनाम इत्येतं प्रसारवाहिनीद्वयम् अन्तरा सन्धिज्ञापनपत्राणाम् आदानप्रदानं समाचरितम्। जापान देशं संयुक्तराज्य अमेरिका ऑस्ट्रेलिया जापान भारत देशानां मध्ये क्वाड इति मन्त्रणायाः आयोजनानन्तरं चतुर्भिः अपि देशैः संयुक्तं वक्तव्यं प्रकाशितम्। चीन देशम् आलक्ष्य प्रकाशिते संयुक्तवक्तव्ये नेतृभिः प्रतिपादितं यत् सम्मेलने वैश्विकं हितम् अन्ताराष्ट्रिय व्यवस्थाम् अथ समन्वित समाह्वानानि उद्दिश्य विचारविमर्शः समाचरितः। केन्द्रीय शिक्षा मंत्री धर्मेन्द्र प्रधानः नवदिल्ली स्थिते नेशनल अप्रेंटिसशिप ट्रेनिंग स्कीम 2.0 इत्येतस्य वेबफलकस्य समारम्भं कृतवान्। योजनायाः अन्तर्गतं प्रशिक्षुभ्यः 100 कोटि मुद्रायाः स्टाइपेंड इति अतिरिक्तराशिं प्रदत्तवान्। उद्योगजगतः आवश्यकतानुगुणं छात्रेभ्यः कौशल प्रशिक्षण प्रदानमुद्दिश्य एषा योजना समारब्धा अस्ति।
केरलराज्ये भूस्खलनेन प्रभाविते वायनाड स्थले मृतकानां संख्या अनुक्रमं समेधमाना अस्ति। सेनायाः नेतृत्वे तत्र साहाय्योद्धारकार्याणि युद्धस्तरे प्रचाल्यमानानि सन्ति। तत्रैव वृष्ट्याधिक्येन हिमाचलप्रदेशस्य भूस्खलन प्रभावितेषु क्षेत्रेषु अथ उत्तराखण्डे भूस्खलनेन केदारनाथ-धाम यात्रामार्गे निरुद्धानां तीर्थयात्रिणां परित्राणाय सहायताभियानं सवेगमस्ति प्रवर्तमानम्। जगद्गुरु रामानन्दाचार्य राजस्थान संस्कृत विश्वविद्यालयस्य 6ठः दीक्षान्त समारोहः समायोजितं गतः। तत्र मुख्यातिथिरूपेण समुपस्थितः राज्यपालः कलराजमिश्रः स्वीय सम्बोधने परामृष्टवान् यत् विश्वविद्यालयः प्राचीन-नव्यज्ञानपरम्परयोः समन्वयं कुर्वन् संस्कृत-संस्कृत्योः प्रसारं कुर्यात्। दीक्षान्त समारोहे राज्यपालः कलराजमिश्रः 12 स्वर्णपदकानि 27 विद्यावाचस्पत्युपाधीन् च छात्र-छात्राभ्यः प्रदत्तवान्। भारत श्रीलंका दलयोः मध्ये क्रीडितायाः क्रिकेट क्रीडा त्रयात्मिकैकदिवसीय श्रृङ्खलायाः प्रथमा क्रीडा समं स्थिता। द्वितीया स्पर्धा रविवासरे खेल्येत। दर्शकाः, सुधीजनानां सकलमपि कार्याचरणं समाजस्य कल्याणाय एव भवति इति तु स्पष्टमेव प्रख्यापयन्ति प्रवाही वार्ताः अपि। आम्, सुधीजनाः तु समाजोपयोगि कार्याचरणानि साम्प्रतं समाचरन्तः सन्ति। परं भारतीयज्ञानप्रसारकाः ऋषिमुनयः तु प्राचीनकालतः एव परहितपरासु प्रक्रियासु एव निजजीवनम् अर्पयन्ति स्म। सत्यं, तेषां तपोबलेन एव अर्जितं संरक्षितं च ज्ञानं सम्प्राप्य साम्प्रतमपि मानवः लाभान्वितः जायमानः अस्ति। अतः अनया भारतीय ज्ञानपरम्परया भविष्ये अपि जनाः येन लाभान्विताः भवेयुः तदर्थम् अनेकविधाः प्रयासाः सन्ति विधीयमानाः। आयान्तु भारतीय रिक्थ संरक्षणपरम् एतादृशमेव विधीयमानं प्रकल्पम् आधृत्य निर्मितम् अवलोकयन्तु विशिष्टं वृत्तं हि एतत्। रिक्थं हि भवति कस्यापि संस्कृतेः सभ्यतायाः वा आधाररूपम्। वस्तुतः रिक्थजातेन एव कस्याः अपि संस्कृतेः उत्कृष्टता स्वतः भवति परिपुष्टा, चिरं च भवति लोकोपस्थिता। यूनेस्को इत्येषा संस्था च एतानि सकलरिक्थानि आधिकारिकरूपेण प्राकृतिक-सांस्कृतिक-मिश्रितश्रेणीषु वर्गीकृत्य वैश्विकपटले उपस्थापयत्। अनतिचिरम् एव यूनेस्को संस्थायाः विश्वरिक्थसमितेः 46तमं सत्रं भारते भव्यतया सम्पन्नतां गतम्। एतच्च प्रथमवारं जातं यदा भारते एतस्य अन्ताराष्ट्रियसम्मेलनस्य भव्यायोजनम् अभवत्। उद्घाटनसत्रे भारतस्य प्रधानमन्त्री नरेन्द्र मोदी रिक्थसंरक्षणपरम् आह्वानमपि कृतवान्। भारत का तो विजन है, विकास भी, विरासत भी। आइए हम सब जुड़े अपनी हेरिटेज को संरक्षित करते हुए टूरिज्म बढ़ाने के लिए। रिक्थोल्लेखे सति संस्कृत-संस्कृत्योः उल्लेखः तु अनिवार्यतया भवति। सम्मेलनस्य प्रतीकचिह्ने अपि तैत्तिरीयोपनिषदः मन्त्रांशः सहनौ यशः इति उल्लिखितः अस्ति। प्राचीनत्वात् संस्कृतं सर्वत्र विद्यते एव। तत् नाम संस्कृतितत्त्वम् एव संस्कृतत्वसाहचर्यात् रिक्थरूपतां भजते इत्यत्रापि क्व संदेहलेशः। भारत का जो विश्व बंधुत्व का नारा माननीय प्रधानमंत्री जी ने हमारे वेद की ऋचाओं से उठा करके दुनिया को दिया है, या जो कॉन्सेप्ट पूरी दुनिया के सामने दिया है, उसको रीइंफोर्स करने की दिशा में बड़ा कदम होगा। भारते विद्यमानानि मन्दिराणि समृद्धायाः भारतीयज्ञानपरम्परायाः वास्तुकलायाः अद्भुतनिर्मितेः च प्रमाणभूतानि सन्ति। मयमतं समराङ्गणसूत्रधारः, अपराजितपृच्छा इत्येते भारतीयज्ञानपरम्परायाः ग्रन्थाः अत्र विशिष्टाः। तत् नाम तेलङ्गानाप्रान्तस्य रुद्रेश्वरमन्दिरं स्यात्, कर्णाटकस्य होयसलेश्वरमन्दिरं वा। वस्तुतः मन्दिराणाम् अद्वितीयताख्यापकानि वैशिष्ट्यानि रिक्थसूच्यां विद्यमानानि भूत्वा भारतवैभवं हि अधिविश्वं ख्यापयन्ति। गर्वविषयः एषः यत् एतस्मिन् एव विश्वरिक्थसमितिसम्मेलने भारतस्य पूर्ववर्तिनः असमराज्यस्य अहोमसंस्कृतेः प्रमाणभूतं मोइदम् इति स्मारकं विश्वरिक्थसूच्यां संयोजितं जातम्।
एवं यूनेस्को रिक्तसूच्यां भारतीयानि 43 स्थलानि साम्प्रतं यावत् जातानि। तावत् क्रमः एषः सततम् अभिवर्धतात् इति कामयामहे वयं रिक्तप्रियाः, रिक्तपोषकाः, रिक्तख्यापकाः च भारतीयाः। गवीश द्विवेदी विहितं वार्तावलीवृत्तं DD न्यूज़। समीक्षकाः शास्त्र संरक्षणपरं वृत्तं श्रुत्वा अग्रे सरामः। वैदिक शास्त्र संरक्षणार्थं प्रयतमानानां विदुषां विचारान् जानीमः। अस्तु, अद्यतने साक्षात्कार प्रभागे अस्माभिः सह अतिथित्वेन निज विचारान् प्रस्तोतुम् उपस्थितः अस्ति केन्द्रीय संस्कृत विश्वविद्यालयस्य वरिष्ठाचार्यः वेदमर्मज्ञः प्रोफेसर मनोज कुमार मिश्र वर्यः। स्वनामधन्यस्य केन्द्रीय संस्कृत विश्वविद्यालयस्य वेद विभागाध्यक्षत्वं निभालयन्तम् अत्र भवन्तं प्रोफेसर मनोज कुमार मिश्रवर्यम् अहं सादरं नौमि। तावत् वार्तावल्याः साक्षात्कारसरण्यां प्रथमं भवतः स्वागतं च करोमि। ज्ञातुकामः अहं यत् सर्वज्ञानमयो हि सः इति तावत् वेदस्य तत्र परिभाषारूपेण एवम् उच्यते। तर्हि सर्वज्ञानमयत्वं वेदे भवति। तर्हि आधुनिकविज्ञानानुगुणं कथमिव तत्र प्रसक्तिः तत्र वेदे तथा आधुनिकविज्ञानस्य अनुसारेण यत्किमपि साध्यते, इदानीं साध्यमानं यत्किमपि अस्ति प्रायोगिकदृष्ट्या तद् वेदे कथमिव न उपलभ्यते इति यः प्रथमः आक्षेपः अस्ति तस्य विषये भवान् किं निरूपयेत्? सर्वज्ञानमयो हि सः इति मनोः उक्तिः वर्तते। सर्वज्ञानमयो हि सः सर्वब्रह्ममयः। सो धर्मोऽपि ब्रह्मणः पूर्वभावः। वस्तुतः किमस्ति, किम् ईश्वरः कस्मिंश्चित् काले न आसीत् इति तु नास्ति। ईश्वरस्य सत्ता सर्वेषु कालेषु वर्तते और तस्य ईश्वरः सर्वथा सर्वज्ञः वर्तते इत्यपि सर्वैरेव ये आस्तिकाः सन्ति तैः सर्वैरपि स्वीक्रियते। तो किम् ईश्वरः कस्मिंश्चिदपि काले ज्ञानविरहितः भवति, सदैव ज्ञानयुक्तः भवति और तस्य यत् ज्ञानं वर्तते तद् ज्ञानमेव वेदः। तो यथा ईश्वरस्य कस्मिंश्चित् काले अभावः नास्ति, तो तस्य ज्ञानरूपस्य वेदस्यापि कस्मिंश्चित् काले अभावः नास्ति। तो यथा ईश्वरः सर्वज्ञः, सर्वज्ञ माने तस्य सः सर्वं जानाति, अतएव ईश्वरः सर्वज्ञः, अतः वेदः अपि सर्वज्ञकल्पः, सर्वज्ञो वा। आचार्य, यथा तत्र सरलसंस्कृतं प्रति तावत् इदानीं जनाः तत्र अधिकमुग्धमानसाः प्रतीयन्ते, तद्वदेव तत्र नाम वेदानां ये भाष्यकाराः सन्ति तेषां भाषा उच्यते यत् तावत् तथा क्लिष्टा भाषा अस्ति, साधारणी तत्र संस्कृतभाषा नास्ति इति। तर्हि आधुनिकसन्दर्भे अपि तेषां भाष्यकाराणां तत्र अर्थावगमनं स्यात्। ते यत्किमपि लिखितवन्तः तर्हि तस्य तात्पर्यम् अधिकाधिकं तत्र जनाः अवगच्छेयुः। तदर्थं नाम नवटीकाकाराः तत्र इदानीं कार्यरताः सन्ति वा? वस्तुतः सरलमानकसंस्कृतम् इदानीम् उपयुज्यते और समयानुगुणम् इदं परिवर्तनं साम्प्रतमपि वर्तते और तस्यैव प्रभावः वर्तते। मयापि अयं साक्षात्कारः कदाचित् सरलेनैव संस्कृतेन दीयते भवत्समक्षं। तो वस्तुतः किमस्ति, यदा सायणभाष्यं, तो सायणभाष्ये केवलं शब्दान् लिखति और तदनन्तरं तस्य अर्थं सरलेनैव संस्कृतेन लिखति असौ। कठिनता कुत्र आयाति, यत्र स मीमांसा प्रक्रियाम् उद्धरति, श्रौतसौतुरम् उद्धरति, प्रातिशाख्यम् उद्धरति, निरुक्तवचनानि उद्धरति, पुनः पाणिनिसूत्राणि उद्धृत्य व्याख्यानं करोति, स्वरप्रदर्शनं करोति। तत्र एवं प्रतीयते यत् येषां तत्र सामान्यं ज्ञानमस्ति संस्कृतविषयकं, तो ते तस्याः भाषायाः ते बिभ्यति।
वस्तुतः यदि तं भागं परित्यज्य कदाचित् भवन्तः सम्पादनं कुर्वन्तु, भवताम् अभीष्टं सरलमार्गकसंस्कृतमेव तत्र आयास्यति। परन्तु यथा सन्धेः अधिकप्रयोगः, समासस्य एवं प्रयोगः, तथा समासस्य तो न्यूनीकरणं कर्तुं शक्यते, और सन्धेः अपि तत्र ह्रासः कर्तुं शक्यते, लोपः तु मास्तु, किञ्चित् नैयून्यं तत्रापि आपादयितुं शक्यते। तो वस्तुतः लघुसमासाः तु आदरणीयाः एव, दीर्घसमासाः न स्युः, तो तत्र अस्माभिः अवधानं देयम्, और जनाः ददत्यपि। इदानीम् अस्माभिरपि चिन्त्यते, यदि किमपि लेखनम् अस्माभिः क्रियते, तत्र अस्माभिः मनसि चिन्त्यते यत् आधुनिकाः ये छात्राः सन्ति, ये आङ्ग्लपरम्परया अध्ययनं कृतवन्तः, तेपि इदानीं संस्कृतम् अधीयते, तो तेषां कदाचित् सौकर्यं स्यात् यदि केवलं स्वभाषा माध्यमेन, मातृभाषा माध्यमेन उत आङ्ग्लमाध्यमेन यदि अध्यापनं क्रियते, तो सम्पूर्णं ज्ञानं तो नैव भविष्यति। तो कथं भाषायाः आत्मानं ते कथं ज्ञातुं प्रभविष्यन्ति। अत एव आधुनिककुलानुगुणं तत्र किञ्चित् परिवर्तनं विधेयं, किन्तु तथापि यदि भवते रोचते, तो तत्र ये व्याख्याकाराः अधिकं सन्धिप्रयोगम् कुर्वन् तत्र सन्धिच्छेदं कुर्वन्तु, स्वयमेव सरलमानिकं मानकसंस्कृतं भविष्यति। तथापि यथा विनोबा भावे वर्यः अथवा अरविन्दघोषवर्यः एवम् आसीत्, तदानीं नाम आस्थाम् एवम् अन्येपि आसन्, तर्हि नाम अस्यामपि परिस्थित्यां तथा भूताः आचार्याः भवादृशाः वा, यत् ये चिन्तयेयुः यत् न एवं विधमपि व्याख्यानं करणीयं, यद्द्वारा आधुनिकाः जनाः ये नाम सरलं मानकम् इच्छन्ति अथवा तेषां बुद्धिः तत्र न गच्छति, सरलमानसंस्कृतम् इति अयं पक्षः मया सर्वथा आद्रियते, अप्रासङ्गिकः अपि वर्तते, समाजानुगुणः अपि वर्तते, किन्तु तत्र भावे महाभागस्य अरविन्दघोषमहाभागस्य विषये मया अत्र किमपि नोच्यते, न निगद्यते। वस्तुतः तेषां किं चिन्तनमासीत् सम्यक्तया जानन्ति, यद्यपि अरविन्दघोषमहाभागस्य यद् वेदव्याख्यानं वर्तते तद्रुचिकरं तु वर्तते, किन्तु बहुषु स्थलेषु मया तस्य व्याख्यानं नाङ्गीक्रियते, किन्तु ते महान्तः सन्ति, अत एव मया अधिक्षेपोऽपि न क्रियते। तथापि सम्भावना अस्ति यत् आधुनिकः टीकाकारः अपि भवेत्। आधुनिकः कथं न भवेत्, यदि कः निर्णुदद्धि। अस्तु, अतः यदि कश्चित् किमपि नवीनं चिकीर्षति तर्हि स करोतु, किन्तु परम्परानुगुणं करोतु। तो ब्राह्मणज्ञानमपेक्षितं, वेदाङ्गज्ञानम् अपेक्षितं, सर्वमपेक्षितम्, आरण्यकादीनाम्। अतएव तत्र सर्वैः नितान्तैः सावधानैर्भाव्यम्। अन्यथा किमस्ति कि स्वबुद्ध्या अर्थाः कल्प्यन्ते, तत्र आधारः नावाप्यते। अन्तिमः प्रश्नः मम, यत् नाम साधारणरूपेण वेदानाम् अध्यापनं तत्र तत्र भवति, नाम भारते भवति, विदेशेषु अपि भवति, परन्तु सर्वत्र यदि वेदाध्यापनक्रमे नाम दर्शनतत्त्वमेव तत्र अधिकायते, तत्र सांस्कृतिकतत्त्वानि नाम तत्र आर्थिकतत्त्वानि, सामाजिकतत्त्वानि वा अधिकानि नाम आगतानि भवेयुः, तदर्थं किं किं सूक्तं तत्र नाम यद् तत्र इदानीं तथा प्रसिद्धं नास्ति, तथाविधं किमपि भवान् उद्बोधयितुम् अर्हति? तत्र वस्तुतः भवन्तः अस्माकं शास्त्रीकक्षायाः पाठ्यक्रमं निभालयन्तु। तत्र वस्तुतः विभिन्नविषय प्रतिपादनपराणि सूक्तानि सर्वेभ्यः वेदेभ्यः अस्माभिः चितानि वर्तन्ते, इदानीं चितानि वर्तन्ते। अब इतोपि यथा सांस्कृतिकदृष्ट्या, आर्थिकदृष्ट्या, राष्ट्रभक्तिदृष्ट्या, भगवद्भक्तिदृष्ट्या एतत् सर्वं तत्र समाहृतं वर्तते। अब यदि कश्चित् आधुनिकविज्ञानादिदृष्ट्या अपि यदि कदाचित् कश्चित् ऊहं करोति,
तो तस्यापि स्वागतं वर्तते, सः करोतु, किन्तु एकवारम् अस्माकं समक्षं प्रदर्शयतु, यतः यदि तद् व्याख्यानं शब्दस्य प्रकृतिं विरुध्य वर्तते तर्हि तद् व्याख्यानम् अवश्यमेव त्याज्यम्। तर्हि अत्र भवता विशिष्य वार्तावली सरण्यां स्वसाक्षात्कारक्रमः अत्र तत्र अस्मत्समक्षं तत्र पुरस्कृतः। एतदर्थम् अत्र भवते तत्र विशेषकार्तज्ञम् अहं समर्पयामि। नमो नमः। अनुगृहीतोऽस्मि। महोदयस्य विचारान् श्रुत्वा वेदप्रशंसकाः नूनमेव सम्प्रेरिताः भवेयुः। अस्तु, अधुना किमपि ससङ्गीतं सम्प्रेषणं ससङ्गीतं प्रकाशनं च भवेत् इति इच्छामि। नूनमेव ससङ्गीतं सम्प्रेरणं तु कार्यक्रमस्य सङ्गीतनिर्झरीक्रमः सन्धारयति। जानामि दर्शकानां मनोमोदाय भवान् निर्झरीक्रमस्य प्रसारणविषये एव स्मरति। अधुना सङ्गीतक्रमः भवत्येव तादृशः क्रमः यम् अस्माकं दर्शकाः अपि प्रतीक्षन्ते। तर्हि दर्शकाः शृण्वन्तु सुमधुरस्वरसङ्गीतयुतं गीतमेतत्। जटाटवीगलज्जलप्रवाह पावितस्थले गले वलम्ब्य लम्बितां भुजङ्गतुङ्गमालिकां डमड्डमड्डमड्डमन्निनादवड्डमार्वयं चकार चण्डताण्डवं तनोतु नः शिवः शिवम्। जटाकटाः सम्भ्रमभ्रमन्निलिम्पनिर्झरी विलोलवीचिवल्लरी विराजमानमूर्धनि तगद्धगद्धगज्ज्वलल्ललाटपट्टपावके किशोरचन्द्रशेखरे रतिः प्रतीक्षणं मम। धराधरेन्द्रनन्दिनी विलासबन्धुबन्धुर स्फुरद्दिगन्तसन्तति प्रमोदमानमानसे कृपाकटाक्षधोरणी निरुद्धदूर्धरापदि क्वचिद्दिगम्बरे मनो विनोदमेतु वस्तुनि। जटाभुजङ्गपिङ्गलस्फुरत्फणामणिप्रभा कदम्बकुङ्कुमद्रव प्रलिप्तदिग्वधूमुखे मदान्धसिन्धुरस्फुरत्वगुत्तरीयमेदुरे मनोविनोदमद्भुतं बिभर्तु भूतभर्तरि। सहस्रलोचनभ्रभृत्य शेषलेखशेखर प्रसूनधूलिधूरणी विधूसराङ्घ्रिपीठभू भुजङ्गराजमालय निबद्धजटजूटकः श्रियै चिराय जायताञ्चकोरबन्धुशेखरः। संगीत परे भक्तिभावे निमग्नाः दर्शकाः कार्यक्रमाय नियतः अर्धहोरात्मकः कालः साम्प्रतं प्रायः समाप्तः एव। कार्यक्रमस्य विषये निजपरामर्शान् विचारान् वा इदानीं दूरदर्शने प्रकाशिते संकेते अवश्यं लिखन्तु। अस्मान् च अधुना आज्ञापयन्तु। तावत् श्रावणमासिकीं शिवभक्तिं समाश्रयन्तु। स्वस्थाः सुरक्षिताः च तिष्ठन्तु। नमो नमः। कदा निलिम्पनिर्झरी निकुञ्जकोटरे वसन् विमुक्तदुर्मतिः सदा शिरस्थमञ्जलिं वहन् विलोललोललोचनोललामभाललग्नकः शिवेति मन्त्रमुच्चरन् कदा सुखी भवाम्यहं कदा सुखी भवाम्यहं कदा सुखी भवाम्यहम्। इमं हि नित्यमेव मुक्तमुत्तमोत्तमं स्तवं पठन् स्मरन् ब्रुवन् नरो विशुद्धिमेति सन्ततं हरे गुरौ सुभक्तिमाशु याति नान्यथा गतिं विमोहनं हि देहिनां सुशङ्करस्य चिन्तनं सुशङ्करस्य चिन्तनं सुशङ्करस्य चिन्तनम्।
ॐ